अभिवादये अहमस्मि सुनील जोशी अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः। भारत पाकिस्तानयोः मध्ये अद्य नवदिल्ल्यां विदेश सचिव स्तरीयं संभाषणं भविष्यति। इदं उभयपाक्षिकं संभाषणं हार्ट ऑफ एशिया सम्मेलनात् पृथक् भविष्यति। अस्मिन् सम्मेलने भागं भजितुं पाकिस्तानस्य विदेश सचिवः प्रतिनिधिमण्डलेन साकं अद्य भारतं आयाति। आमान्यते यद् अस्मिन् संभाषणे उभयपाक्षिक विषयैः सह पठानकोट आतंक्याक्रमण प्रकरणमपि उत्थापयिष्यते। एतद् अतिरिच्य उभयोः देशयोः मध्ये मौलाना मसूद अजहर प्रकरणेपि संभाषणं संभवति। सर्वोच्च न्यायालयेन विजय माल्या इत्यस्य ऋणादान प्रकरणे अद्य वादश्रवणं विधीयते। ध्येयमस्ति यत् विजय माल्या मार्च मासस्य द्वितीय दिनांकात् देशं त्यक्तवान् आसीत्। अत्रांतरे राज्यसभायाः आचार समित्या सांसदस्य विजय माल्यायाः विनिष्कासनस्य संस्तुतिः कर्तुं निर्णीतमस्ति। एतदर्थं च विजय माल्या इत्यस्मै निजस्थितिं स्पष्टीकर्तुं समित्या सप्ताहावधिकं समयप्रदानं कृतमस्ति। एतद्विषयिणी सूचना राज्यसभायाः आचार समितेः अध्यक्षेण डॉक्टर कर्णसिंहेन प्रदत्ता। अन्तिम निर्णयार्थं समितेः आगामि उपवेशनं मई मासस्य तृतीये दिनांके भविष्यति। संसद सत्रस्य प्रथमे एव दिने उत्तराखण्डे राष्ट्रपति शासन प्रवर्तन प्रकरणे कतिपय विपक्षी दलैः संसदि प्रशासनं विरुद्ध्य भूरि कोलाहलः कृतः, येन राज्यसभायाः कार्यान्वयनं नैकवारं प्रतिबाधितं। ततश्च अन्ते पूर्णदिवसाय राज्यसभा स्थगिता जाता। तत्रैव लोकसभायाः प्रथमे एव दिने सिख गुरुद्वारा संशोधन विधेयकं परिचर्चानन्तरं अनुमोदितम्। एतस्मिन् सत्रे प्रशासनेन कतिपय प्रस्तावाः विनिश्चिताः सन्ति। यदन्तर्गतं लोकसभायां त्रयोदश विधेयकानि राज्यसभायां च एकादश विधेयकानि अभ्युपगमितुम् उपस्थापयिष्यन्ते। सम्प्रति द्रुतवार्ताः। उत्तराखंड उच्च न्यायालये कांग्रेस दलस्य नवविद्रोही विधायकानां सदस्यता निरसन सम्बद्ध याचिकायाम् अद्य वादश्रवणं भविष्यति। राज्य राष्ट्रपति शासन विषये सर्वोच्च न्यायालयेन बुधवासरे वादश्रवणं करिष्यते। पश्चिम बंगाले विधानसभा निर्वाचनानां चतुर्थ चरणस्य मतदानं ह्यः अवसितम्। तत्र हि आहत्य सायं पञ्चवादनं यावत् प्रतिशतं 78% मतदानं जातमासीत्। षडोत्तर द्विसहस्रतम वर्षीय मालेगांव विस्फोट प्रकरणे अभियुक्तीकृताः समेपि अष्ट जनाः विमोचिताः। विस्फोटेस्मिन् 37 जनाः मृताः आसन्। इशरत जहान प्रकरणे केन्द्रीय गृह राज्य मंत्री किरण रिजिजू वर्यः प्रतिपादयति यद् राष्ट्रीय सुरक्षाभिः सह न कोऽपि सन्धिर्विधास्यते। ह्यः चिररात्रौ पादोन द्विवादने दिल्ल्यां मंडी हाउसस्थे फिक्की सभागारे भृशम् अग्निकाण्डं दुरापन्नम्। तत्र हि अग्निं शमयितुं 40 अग्निशमन वाहनानि सम्प्राप्तानि। अत्रान्तरे द्वौ अग्निशमनाधिकारिणौ अपि वर्णितौ संसूच्येते। पञ्चराज्यानां नवसांसदैः ह्यः राज्यसभा सदस्यत्वेन शपथग्रहणं कृतम्। एतेषु कांग्रेस दलस्य 5, मार्क्सवादी कम्युनिस्ट दलस्य 2, भाजपा दलस्य 1, शिरोमणि अकाली दलस्य चैकः सांसदाः समाविष्टाः सन्ति। जेएनयू मध्ये तथोक्त राष्ट्रद्रोही घोषोच्चार प्रकरणे आरोपितः छात्रः उमर खालिदः एकसत्रात् निष्कासितः। छात्रसङ्घाध्यक्षाय कन्हैया कुमाराय 10,000 रूप्यकाणां दण्डोऽपि संश्रावितः। उत्तर प्रदेशे ग्रेटर नोएडायां दादरी क्षेत्रे ह्यः आरक्षिबल लुण्ठकानां मध्ये संजात संघर्षे आरक्ष्युपनिरीक्षकः अख्तर अली वीरताङ्गतः। आरक्षिबलेन प्रकरणेत्र एकः औरंगजेब नामको जनः निगडीकृतोऽस्ति। समस्तेऽपि देशे प्रचण्ड निदाघलहरी प्रवर्धते तमाम्। ओडिशायाः तितलागढ़ क्षेत्रे तापमानं 48 डिग्रीतोऽपि पारङ्गतम्। तत्रैव अरुणाचल प्रदेशे अतिवृष्टि कारणेन जनजीवनं प्रयाकुलितमस्ति। भारतीय नौकायन क्रीडकेन दत्तु भोकानलेन एतद्वर्षीय फीसा एशिया ओशियाना ओलंपिक श्रृंखलायाः पुरुषैकल स्पर्धायां रजत पदकं विजित्य रियो ओलंपिक स्पर्धायै योग्यता पादानं कृतम्। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।